मन्ये वन्दे संस्कृतमातरम् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। नमो नमः। भवतां सर्वेषां हार्दं स्वागतमस्ति। नेपाल अन्तर्जालिक विद्यापीठद्वारा सञ्चालितायाम् अस्यां कक्षायां भवतां सर्वेषां हार्दं स्वागतं। गुरु हल्का इको अझै आइरहेको छ गुरु। इको आयो? हजुर, दुईटाबाट नजोडिनु एउटैबाट हुन्छ, यतिको काम चल्छ सर। ल पालै पालो अभ्यास गरौँ। पहिला म बोल्छु, माइकमा बोले जस्तो अलिक इको भयो नि, आज यसलाई पनि मिलाउँला है। अनि तपाईँहरू एकछिन अभ्यास बोल्नु भनेपछि मात्रै बोल्नु होला है। पहिला म उपस्थापन गर्छु। पूर्वमहं वदामि अनन्तरं भवन्तः अनुवदन्तु। यो अस्माकं मिसिनहरू नि कहिले के हुन्छ, यन्त्राणां विश्वासः नास्ति। अस्तु, अग्रे गच्छामः। कदा इति तत्र पाठः वयं गतकक्षायां पठितवन्तः न वा? एषा बालिका पाठं पठति इति कृत्वा कदा पठति, कदा समयवाचके समय बुझाउने अर्थमा हामीले कदा कहिले भनेर हामीले पढ्दछौँ हैन। र कदा पठति भनेर हामीले अभ्यास गर्यौँ। अनि त्यसपछि हामी अगाडि जाने क्रममा कदा इति प्रयोग कृत्वा प्रयोगद्वारा प्रश्न निर्माणं कुर्वन्तु हामीले प्रश्न निर्माण पनि गर्यौँ। र हजुरहरूले प्रश्न निर्माण गर्नुभयो। उत्तराणि यत्र सन्ति प्रश्न निर्माणं कृतवन्तः तदभूत्। तथा च इदानीम् अधिक अभ्यासं कुर्मः। अत्र कोष्ठकस्य साहाय्येन अष्टवाक्यानि रचयन्तु इति अस्ति। अत्र स ते इति बहुवचनं। यथा सः गीतं शृणोति, सः गीतं शृणोति, ते गीतं शृण्वन्ति। गीतं शृणोति, अत्र सः गीतं शृणोति, ते गीतं शृण्वन्ति। मध्ये इदानीम् अस्ति, बीचमा त्यहाँ इदानीं छ हो, मध्ये इदानीम् अस्ति। इदानींले इदानीम् अहिले सः इदानीं गीतं शृणोति। स इदानीं गीतं शृणोति, स कदा गीतं शृणोति, स कदा गीतं शृणोति इति प्रश्नः। ऊ कहिले गीत सुन्छ? स इदानीं गीतं शृणोति इति उत्तरं। समीचीनं। ते कदा गीतं शृण्वन्ति, तिनीहरू कहिले गीत सुन्दछन्? शृणोति, शृण्वन्ति। अत्र कुत्र गमिष्यन्ति? गमिष्यन्तिलाई के गर्ने? गमिष्यन्ति अत्र बहुवचनं। कुत्र गमिष्यन्ति, कुत्र गमिष्यति, एवं कृत्वा का, कदा, कुत्र गमिष्यति, काः, कदा, कुत्र गमिष्यन्ति, कोहरू कहिले कहाँ जानेछन् इति अत्र प्रश्नात्मकम् अस्ति। त यतिखेर यसो गर्नेछन्, एवं करिष्यन्ति, अनन्तरं पृच्छन्ति, तरन्ति, कथयन्ति, येषु अर्थे अपि कदा इत्यस्य अभ्यासं वयं कर्तुं शक्नुमः। कदा यसको अभ्यास हामी गर्न सक्दछौँ है। त एवं रीत्या वयं गच्छामः। गुरु इदानीम् अर्थ किं भवति? इदानीम् अहिले, अहिले हाल इति। कदा शृण्वन्ति, इदानीं शृण्वन्ति, इदानीम् अहिले। इदानीं वयं संस्कृतं पठामः, इदानीं वयं भाषाभ्यासं कुर्मः, इदानीं वयम् अभ्यासं कुर्मः।
एवं प्रकारेण इदानीं शब्दस्य प्रयोगः। समीचीनम्। अत्र भवन्तः वाक्यरचनां कुर्वन्तु। कुर्वन्ति वा वदन्ति वा? आं गुरु। वदन्तु। सः कदा गीतं शृणोति? सः इदानीं गीतं शृणोति। अहं कदा भोजनं करोमि? उत्तमम्। इदानीं भोजनं करोमि। वयं भव- भोजनं करोमि भएन। करोमि। भवन्तः कदा कथां कथयन्ति? करामि। भवान् कुर्मः। कुत्र गमिष्यन्ति? कुर्मः। वयं कुर्मः। इदानीं। अहं कथा कथयन्ति। भवान् कदा कथां कथति? ते सरोवरे तरति। वयम् इदानीं कथां कथयन्ति। इदानीं वयं कथयामः। वयं वयं कथयामः। कथामः। अहं कथयामि। अहं कथयामि। वयं कथयामः। कथयामः। का कदा भोजनं करोति? का इदानीं भोजनं सा इदानीं करोति। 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 सा हुन्छ उत्तरमा। काः कदा भोजनं हुन्छ करोति। काः कृतवन्ती हुन्छ। करोति। का करोति। काः कुर्वन्ति। कुर्वन्ति। का करोति। का के काः इति रूपाणि। का करोति। काः कुर्वन्ति। भवान् कदा वृक्षं स्पृशति? अहम् इदानीं वृक्षं स्पर्शयामि। स्पृशामि। स स्पृशति। अहं स्पृशामि। एवं। अस्तु। इतः भवन्तः अभ्यासं कुर्वन्तु। यहाँबाट यो वाक्यलाई लिनु होला हजुरहरूले। एतद् वाक्यं स्वीकृत्य अभ्यासं कुर्वन्तु। समीचीनम्। अत्र वाक्यानि इतः रचनां कर्तुं शक्नुवन्ति भवन्तः स्वयमेव। अग्रे गच्छामः। अद्य श्वः परश्वः प्रपरश्वः ह्यः परह्यः प्रपरह्यः एतेषाम् अव्ययानाम् अभ्यासं कुर्मः वयं। समीचीनम्। यी अव्ययहरू हाम्रो दैनिक प्रयोगमा आउँदछन् र यी अव्ययहरूको प्रयोगद्वारा वयं प्रतिदिनं सम्भाषणं कुर्मः। स्पष्टम्? अत्र पश्यन्तु। अद्य कः वासरः अस्माकं? रविवासरः। चिन्तयन्तु अद्य सोमवासरः। मानौ आज सोमवासरः हो। ल त्यसो गर्दाखेरि मानौ इति वदन्ति न वा? गणित विषये एक्स मानौ इति वदन्ति न वा? तथैव अद्य सोमवासरः इति चिन्तयन्तु। अभ्यासाय पश्चात् पुनः रविवासरं कृत्वा अभ्यासं कुर्मः। ल फेरि रविवासरको अभ्यास गरौँ। इदानीम् अद्य सोमवासरः। ह्यः अद्य सोमवासरः। ह्यः रविवासरः। ह्यः रविवासरः। श्वः मंगलवासरः। ह्यः परह्यः। ह्यः परह्यः शनिवासरः।
प्रपरह्यः प्रवासरः प्रपरह्यः कः वासरः शुक्रवासरः अस्तु परश्व बुधवासरः प्रपरश्वः गुरुवासरः Yes. अत्र ध्यानेन पश्यन्तु अद्य आज श्वः भोलि परश्व पर्सि प्रपरश्व भोलिको पनि भोलि किं भवति नेपाली भाषायां निकोर्सी निकोर्सि निपर्सि वदन्ति न वा अद्य श्वः परश्वः प्रपरश्वः समीचीनम् अद्य आज श्वः भोलि परश्वः पर्सि प्रपरश्वः निकोर्षि यः यः परह्यः प्रपरह्यः ल अद्य रविवासरः अद्य कः वासरः रविवासरः आजको अब साँच्चीकैमा आयो अद्य रविवासरः श्वः सोमवासरः श्वः कः वासरः श्वः सोमवासरः परश्वः मंगलवार कः वासरः परश्वः मङ्गलवासरः मंगलवासरः प्रपरश्व बुधवासरः बुधवासरः प्रपरश्व बुधवासरः वासरः अस्तु अद्य रविवासरः यः शनिवासरः यः कः वासरः शनिवासरः यः शनिवासरः परह्यः कः वासरः शुक्रवासरः परह्यः शुक्रवासरः प्रपरह्यः कः वासरः प्रपरह्यः गुरुवासरः गुरुवासरः समीचीनम् अत्र एवं अध्यासं भवन्तः भोलिको भोलि होइन गुरु हो पर्सि भनेको भोलिको भोलि परस्व भनेको प्रपरश्व भनेको चाहिँ भोलिको भोलिको भोलि निको पर्सि निको पर्सि भन्ने निको पर्सि प्रपरश्व निको पर्सि है अस्तु अद्य कः वासरः पुनः श्रीमन्त यो पहिला यो बुझाउन न गुरु यो भन्नाले या भनेको अत्र अहं लिखामि चिन्ता मास्तु अद्य अत्र लेखन मिल्छ त या भनेको हिजो भइहाल्यो नि या भनेको हिजो है हेर्नु अद्य आज लिखन्तु रह्य श्वः भोलि अद्य अरूले माइक अफ गर्नु अद्य श्वः परश्वः पर्सि कुर्सी कुर्सी अस्तिको हिजोलाई चाहिँ के भन्नु हो परन्तु अस्ति नै हो प्रपरह्य निकोर्सी त भयो भूतमा जाँदा किं भवति अस्ति नै हो अस्ति नै भन्ने नेपाली भाषायां किं वदामः अस्माकं नेपाली शिक्षकः अस्ति अत्र कः अस्ति गुरु परश्वलाई हाम्रोमा अहिले पनि परशु भन्छ क्या झन अस्ति भन्छ गुरु झन अस्ति
झन् अस्ति भन्ने हिजो अस्ति झन् अस्ति भन्छन् के अरे अब हाम्रोतिर चाहिँ अब ती त्यही नै बोले अब यता बोल्दाखेरि पूर्वेलीतिर नै थपिदियो नि। अस्तु अस्तु अभ्यासं कुर्मः वाक्यानि वदामः अन्यभाषायां किमपि वदति चिन्ता मास्तु वयं संस्कृतं पठामः समीचीनम् अद्य आज अद्य रविवासरः श्वः सोमवासरः परश्वः मङ्गलवासरः प्रपरश्वः बुधवासरः बुधवासरः यः यः रविवासरः रविवासरः यः रविवासरः वा यः शनिवासरः परह्यः शुक्रवासरः प्रपरह्यः गुरुवासरः गुरुवासरः एवम् अद्य अत्र पश्यन्तु अद्य बुधवासरः अस्ति यः अत्र किं भवति अद्य बुधवासरः अस्ति चेत् यः भौमवासरः मङ्गलवासरः आसीत् भूतकाले अद्य अस्ति यः आसीत् अद्य अस्ति श्वः यः आसीत् अद्य गुरुवासरः अस्ति यः बुधवासरः आसीत् अद्य शुक्रवासरः अस्ति अत्र किं भवति रिक्तस्थाने आसीत् यः गुरुवासरः आसीत् यः कः वासरः आसीत् यः गुरुवासरः आसीत् अस्तु यः आसीत् हिजो थियो अस्ति वर्तमानकालः आसीत् भूतकालः देवा अस्ति प्रचण्ड अस्ति बीपी कोइराला आसीत् बीपी कोइराला आसीत् लक्ष्मी प्रसाद कोटा आसीत् मदन भण्डारी आसीत् स्पष्टम् कुन लकार हो? अवगच्छामि गुरु लङ है अस्तु भविष्यलाई के छ त गुरु? अस्ति चिन्ता मास्तु भविष्यति श्वः भविष्यति त्यसको अभ्यास हामी गर्छौँ विस्तारमा है इदानीं भूतकालस्य अभ्यासः अद्य अस्ति यः आसीत् श्वः भविष्यति भविष्यत्काललाई भनेको भविष्यति एवं रीत्या तद्विषये पश्चात् अभ्यासं कुर्मः समीचीनम् अद्य श्वः परश्वः प्रपरश्वः यसलाई अहिले रटिहालौँ त 1 मिनेटमा तपाईँले पाठ गरेर माइक अफ गरेर 5 खेप पढ्नु होला हजुरहरु अद्य श्वः परश्वः प्रपरश्वः यः परह्यः प्रपरह्यः एकदम 5 खेप भनौँ पञ्चवारं वदन्तु अद्य श्वः परश्वः प्रपरश्वः यः परह्यः प्रपरह्यः अद्य किम् अस्ति यः परह्यः प्रपरह्यः किं किम् आसीत् इति भूतकाले आसीत् इति क्रियायाः प्रयोगो भवति एतावत् भवन्तः स्मृत्वा अभ्यासं कुर्वन्तु समीचीनम् इदानीं पश्यामः अद्यः श्वः परशुरः इदानीम् अस्य रूपाणि पश्यन्तु वर्तमानकाले जानन्ति अस्ति बहुवचने किं भवति सन्ति स अस्ति ते सन्ति अहम् अस्मि वयं स्मः इदानीम् अहं रूपचतुष्टयमेव कृतवान् तत्र भूतकाले
भूतकाले किं भवति? आसीत् सः आसीत्। ते ते आसन्। सः आसीत् त्यो थियो, ते आसन् तिनीहरू थिए। अहम आसम्। अहम आसम् म थिएँ। अहम आसम् प्रथमजा। अहम आसम् वयम् आस्म इति। सः आसीत् भवान् आसीत्। भवान् ह्यः भक्तपुरे आसीत्। तपाईं हिजो भक्तपुरमा हुनुहुन्थ्यो। भवान् ह्यः भक्तपुरे आसीत्। अद्य काष्ठमण्डपे अस्ति। समीचीनम्। ते बालकाः ह्यः विद्यालये आसन्। नमस्कार गुरुदेव। अद्य गृहे सन्ति। नमस्कार पुष्पजी, इदानीम् आगच्छति वा? अस्तु, भूतकालस्य प्रसङ्गः अस्ति। सः आसीत्, ते आसन्। अत्र बहु रूप वचनभेद। यो त हजुरहरूले कुरो बुझिसक्नुभयो नि। सः एकवचनं, ते बहुवचनं। हामी अगाडिदेखि अभ्यास गर्दैछौँ। सः आसीत् त्यो थियो, ते आसन् तिनीहरू थिए। ह्यः सः ह्यः विद्यालये आसीत्। अद्य सः गृहे अस्ति। न वा? ते ह्यः भक्तपुरे आसन्। ते अद्य गृहे सन्ति। अहं ह्यः साधो बाटो मध्ये आसम्। अहम् अद्य वयं ह्यः कुत्र आस्म? पोखरायाम् आस्म। वयं ह्यः पोखरायाम् आस्म। हामी थियौँ। म थिएँ भन्नुपर्दा अहम् आसम्। म थिएँ। अहम् पोखरायाम् आसम्। अहम् ग्रामे आसम्। अहम वीरगन्जे आसम्। अहम् वीरगञ्जे आसम्। अहम् झापायाम् आसम्। वदन्तु, अहम् कुत्र कुत्र आसम् वदन्ति वा? अहम् कुत्र आसम्, कुत्र अस्मि? अहं काष्ठमण्डपे आसम्। वयम् अहम सरलाह्याम् आसम्। अहं सानेपाल नगरे आसम्। वयं काठमाडौँ अस्मि। अहम याम् अहम परह्यः सरलाह्याम् आसम्। समीचीनम्। इदानीं कुत्र अस्ति? भवान् कुत्र अस्ति? इदानीम् अहम बारायाम् अस्मि। इदानीम् अहं बारायाम् अस्मि। पूर्वं सरलायाम् आसम्। अवगच्छन्ति? आसीत्, आसन्, आसम्, आस्म। भवान् भवती नायकः गायकः आसीत्। गायकः आसीत्, गायकाः आसन्। अहम् आसम्, वयम् आस्म। भवान् आसीत्, भवन्तः आसन्। भवती आसीत्, भवत्यः आसन्। अहम् आसम्, वयम् आस्म। भूतकाले। इदानीं वाक्यानि पश्यामः। उच्चैः पठन्तु इति अत्र लिखितमस्ति। कः पठति एतत् वाक्यानि? एतानि वाक्यानि कः पठति? कः पठति? अस्तु, पठतु। सबिना देवीजी पठतु। पठतु। मध्यम पुरुषको मा हुँदैन, के हुन्छ होला? मध्यम पुरुषे भवति। मध्यम पुरुषे भवति। पश्चात् कुर्मः तस्य अभ्यासं। वदन्तु, देवीजी पठतु। पूर्वम् अहं बालः आसम्। इदानीं युवकः अस्मि। इदानीं कः समयः? इदानीम् 1 वादनम् अस्ति।
दिवाकरः प्रातः गृहे आसीत् इदानीं विद्यालये अस्ति सुदेशः पूर्वं केरले आसीत् इदानीं काश्मीरे अस्ति सरला प्रातः कार्यालयं गतवती इदानीं सा नाट्यगृहं गच्छति पूर्वं कन्दुकं सुधाकरस्य हस्ते आसीत् इदानीं मम हस्ते अस्ति पश्चात् सुरेन्द्रस्य हस्ते भविष्यति अत्र पूर्वम् अहं बालः आसम् पहिला म बालक थिएँ इदानीं युवकः अस्मि अहिले युवक छु आसम् अस्मि न वा पूर्वम् अहं ग्रामे आसम् इदानीं नगरे अस्मि पहिला म गाउँमा थिएँ अहिले इदानीं नगरे अस्मि इदानीं कः समयः कश्चित् पृच्छति अहिले कति बज्यो इदानीं कः समयः इदानीम् 1:00 अस्ति इदानीं कः समयः इदानीम् 1:00 अस्ति अहिले इदानीं सपाद 9 अस्ति इदानीं सपाद 9 वा पादोन 9 इदानीं कः समयः इदानीं पादोन 9 अस्ति दिवाकरः प्रातः गृहे आसीत् प्रातः बिहान घरमै थियो प्रातः गृहे आसीत् इदानीं विद्यालये अस्ति अहिले स्कुलमा छ अवगच्छन्ति इदानीं प्रातः कुत्र आसीत् कुत्र अस्ति अत्र इदानीं प्रयोगं कर्तुं शक्यते इदानींले हामीले पहिला र भूत र भविष्यलाई वर्तमानलाई जोड्दै छौं है सुदेशः पूर्वं केरले आसीत् सुदेश पहिला केरलातिर थियो इदानीं काश्मीरे अस्ति सरला प्रातः कार्यालयं गतवती इदानीं सा नाट्यगृहं गच्छति पूर्वं कन्दुकं सुधाकरस्य हस्ते आसीत् पूर्वं कन्दुकं कस्य हस्ते आसीत् सुधाकरस्य हस्ते आसीत् इदानीं अहिले मेरो हातमा छ पश्चात् सुरेन्द्रस्य हस्ते भविष्यति पछि सुरेन्द्रको हातमा हुनेछ भन्दाखेरि चाहिँ भवति भविष्यति हुनेछ भवति हुन्छ भविष्यति हुनेछ अस्तु वाक्यानि वदन्ति वा भवन्तः पूर्वं कुत्र आसन् भवान् कुत्र आसीत् इदानीं कुत्र अस्ति पश्चात् कुत्र भविष्यन्ति वक्तुं शक्नुवन्ति वा अहं भवान् भवती सः सा एतेषां शब्दानां प्रयोगं कुर्वन्तु नायक गायक लेखक मन्त्री नृपः कुत्र आसीत् प्रयोगं कृत्वा वाक्यानि वदन्तु अहं पूर्वं बालकः अस्मि आसम् पूर्वं बालकः आसम् इदानीम् अहं युवकः अस्मि अहं गोरखायाम् आसम् इदानीं पर्वते अस्ति अहं पूर्वं चितवनग्रामे आसम् अद्य काष्ठमण्डपनगरे अस्मि त्यसरी भन्न मिल्छ नि गुरुजी मिलो अहं गोर्खायाम् आसम् इदानीं काष्ठमण्डपे अस्मि किन नमिल्नु उत्तमम् अन्य वदन्तु क्रमेण पालै पालो अहं पोखरा नगरे अस्मि उत्तमम् अहं पोखरा नगरे अस्मि मिल्छ गुरु
मिलो नि अहम पोखरा नगरे अस्मि पूर्वम ग्रामे आसम पहिला गाउँमा थिए इदानीं पोखरा नगरे अस्मि पूर्वम काष्ठमण्डपे आसम समीचीनम् भगिन्यः पूर्वं महोत्तरी मण्डले आसन् इदानीं चितवनमण्डपे सन्ति मण्डले सन्ति। उत्तमं समीचीनम् वदन्तु अन्ये पूर्वं केपी ओली प्रधानमन्त्री आसीत् इदानीं प्रचण्डः प्रधानमन्त्री अस्ति पूर्वं नेपाले राजतन्त्रम् आसीत् इदानीं गणतन्त्रम् अस्ति गतवर्षे जलप्रवाहः न आसीत् इदानीम् अधिगत जलप्रवाहः जलवृष्टिः अस्ति न वा गतवर्षे कोरोना आसीत् इदानीं नास्ति एवं वदन्ति वा वदन्तु वाक्यविस्तारं कुर्वन्तु वदन्तु यः अर्याल महोदय कक्षायां न आसीत् अद्य कक्षायाम् अस्ति न अवगच्छन्ति वा यः कक्षायां न आसीत् अद्य कक्षायाम् अस्ति उत्तमं कः न आसीत् कः अस्ति वदन्ति वा कः न आसीत् कः अस्ति पूर्वं नेपाल हिन्दू राष्ट्रे अस्ति आसीत् इदानीं नेपाल धर्मनिरपेक्षे अस्ति पूर्वं हिन्दूराष्ट्रम् आसीत् इदानीं हिन्दूराष्ट्रं नास्ति समीचीनम् पूर्वकाले किं वदति ठीक है गुरुजी के एवं रीत्या भवन्तः स्वयं 20 वाक्यलेखनं कुर्वन्तु समीचीनं वाक्ये पूर्व 14 अञ्चल आसीत् इदानीं नास्ति पूर्वं 14 अञ्चल आसीत् इदानीं नास्ति उदाहरणानुगुणं रिक्तस्थानानि पूरयन्तु उदाहरण अनुसार खाली ठाउँ भरौँ है प्रातः विद्यालये आसम् इदानीम् उद्याने अस्मि प्रातः विद्यालये आसम् बिहान म स्कुलमा थिएँ इदानीम् उद्याने अस्मि अहिले बगैँचामा छु इदानीं कुत्र अस्मि इदानीम् उद्याने अस्मि कार्यालये आसम् गृहे अस्मि अहं कार्यालये आसम् इदानीं गृहे अस्मि उत्तमम् पूर्वम् एषः बालः आसीत् इदानीं युवकः अस्ति पूर्वम् एषः बालः आसीत् इदानीं युवकः अस्ति उत्तमम् अभ्रमन् कश्चित् भेदः पश्यन्ति अभ्रमन् पूर्वकाले ते वने अभ्रमन् इदानीं बाजारे नाटकं पश्यन्ति पूर्वं ते वने अभ्रमन् थोरै पृथक क्रिया आयो यहाँ हामीले अस धातुको आसित भए जस्तै भ्रमतिको अभ्रमण पठतिको भ्रमतिको बहुवचनमा अभ्रमत अभ्रमताम अभ्रमण अपठत अपठताम अपठन यस्ता रूपहरू बन्दछन् है बिस्तारै हामी अभ्यासमा फेर्दैछौँ
पूर्वं ते वने अभ्रमन् इदानीं सभागारे सभागारे नाटकं पश्यन्ति। नाटकं पश्यन्ति। सभागारमा नाटक हेर्दछन्। उत्तमम्। प्रातः विद्यालये आसम् इदानीम् उद्याने अस्मि। उत्तमम्। वयं अगणयामः। वयं तान् वयं तान् अगणयामः। तेभ्यः इदानीं तेभ्यः इदानीं तेभ्यः फलानि यच्छामः। यच्छामः। वयं तान् अगणयामः। हामीले तिनीहरूलाई गन्ती गर्यौं। इदानीं तेभ्यः फलानि यच्छामः दद्मः। यच्छामः भनेको दद्मः। ताः कथाम् अलिखन्। कदा? पूर्वे यः अथवा पूर्वे पूर्वकाले ताः कथाम् अलिखन्। इदानीम् अद्य ताः कथायां पठनं कुर्वन्ति। अद्य अथवा इदानीं कथायाः पठनं कुर्वन्ति। समीचीनम्। इदानीं कथायाः पठनं कुर्वन्ति। समीचीनम्। 5 नम्बरको एकचोटि फेरि बुझाइदिन्छु नि। वयं तान् अगणयामः। गणयति भनेको गणना गर्नु हो, गन्ती गर्नु। अगणयामः गन्ती गर्यौं। गन्ती गर्यौं भूतकाले। वयं अगणयामः हो, हामीले तिनीहरूलाई गणना गर्यौं। इदानीं तेभ्यः फलानि यच्छामः। अहिले तिनीहरूलाई फल दिँदछौँ। गन्ती गर्यौं अनि 5 वटा आँप चाहिने रहेछ। इदानीं फलानि गन्ती गर्यौं। वयम तान अगणयाम भनेको चाहिँ हामीले उनीहरूलाई गणना गर्यौं भन्ने कुरो भयो। त्यसपछि अहिले चाहिँ उनीहरूलाई फल दिँदैछौँ भन्ने अर्थ लाग्यो नि। वयम तान अगणयाम गन्ती गर्यौं। कति फलानि आवश्यकानि सन्ति इति वयं कृतवन्तः न वा? कति फलानि आवश्यकानि इति वयं गणनां कृतवन्तः। तत्पश्चात् वयं फलदानं कृतवन्तः। दद्मः यच्छामः पर्यायवाची ल। दिनु अर्थमा नै यच्छति क्रियाको पनि प्रयोग हुन्छ। दाण यच्छ। ददाति भन्नु र यच्छति भन्नु एउटै अर्थ हो। दद्मः यच्छामः। गुरु दिगच्छामः पनि हुन्छ। दिगच्छामः भन्ने दिनुमै हो गुरु त्यो। साउन्ड आउनु गुरु। गुरुको साउन्ड अलि क्लियर भएन। बन्द भइरहेछ। माइक्रोफोन म्युट भइरहेछ। हजुर किम वदति? भाइ अहिले भयो। अघि साउन्ड आएको थिएन, हजुरको भोल्युम आएको थिएन, अहिले आयो। ध्वनि न आसीत् वा? अस्तु। इदानीं वयम् अग्रे गच्छामः। इदानीं किञ्चित् अग्रे अभ्यासं कुर्मः। यच्छामः भनेको के गुरु? हजुर यच्छामः भूतकालः। भूतकालस्य सम्यक् अस् धातु। अस् धातु इति कृत्वा वयम् अत्र चित्राणि पश्यामः। अस् धातु भनेको अब यो क्रियाको चाहिँ धातुको रूप हुन्छ। अस् धातुको अस्ति छ भनेको अस्ति सन्ति हो। संस्कृत भाषायां संस्कृत व्याकरणे क्रियापदं कर्तृपदं च सामान्यतया सर्वे जानन्ति। पहिला कर्ता कर्म करण अपादान संप्रदान इत्यादि कारक हुँदछन् हो। पश्चात गच्छति पठति खादति लिखति हँसति इत्यादि हुन्छ। तत्र क्रियाको मूल चाहिँ के हुन्छ? धातु हुन्छ। क्रियायाः मूलं धातुः भवति। क्रियाको मूललाई धातु भनिन्छ भने कर्ताको मूललाई के भनिन्छ? प्रातिपदिकम। किम वदामः? प्रातिपदिकम।
तत् प्रातिपदिक विषय पश्चात चिन्तयामः। अस धातु अस्ति क्रियाको मूललाई हामीले के भन्यौं? अस धातु भन्यौं। ल तस्य रूपाणि अभ्यासं कुर्मः। एषः बालकः अस्ति। एषः कः अस्ति? बालकः अस्ति। पूर्वम् एषः शिशुः आसीत्। पहिला अहिले बालक छ, पहिला यो शिशु थियो हैन? एषः युवकः अस्ति। पूर्वम् एषः कः आसीत्? बालकः आसीत्। एषा युवती अस्ति। अत्र युवती पश्यतु, एषा युवती अस्ति। पूर्वम् एषा बालिका आसीत्। पहिला यिनी बालिका थिइन्। एषा वृद्धा अस्ति। वृद्धा पश्यन्तु, पूर्वम् एषा युवती आसीत्। इदानीं तस्य समस्त रूपाणि वयं पुनः एकवारम् अवलोकयामः। अघि कश्चित् पृच्छति यसको मध्यम पुरुष हुँदैन गुरु इति कश्चन पृच्छति। इदानीं पहिला वाक्य स्तरमा अभ्यास गर्छौं, तत्पश्चात् प्रयोगं कुर्मः, अनन्तरं विशिष्ट अध्ययनं कुर्मः। इदानीं विशिष्ट रूपेण अवगच्छामः। वर्तमानकाले अस्ति, स्तः सन्ति, भवान् अस्ति, भवन्तौ स्तः, भवन्तः सन्ति, त्वम् असि, युवां स्तः, यूयं स्तः, अहम् अस्मि, आवां स्वः, वयं स्मः। तर्हि भूतकाले आसीत्, आस्ताम्, आसन्, सः आसीत्, तौ आस्ताम्, ते आसन्। ठीक छ? त्वम् आसीः, तिमी थियौ, त्वम् आसीः, युवाम् आस्तम्, यूयम् आस्त, अहम् आसम्, आवाम् आस्व, वयम् आस्म। समीचीनम्? अस्तु। इदानीं भवन्तः प्रथम मध्यम उत्तम पुरुषाणां प्रयोगं कृत्वा वाक्यानि वदन्ति वा? किम् आसीत्, किं सन्ति? अत्र दुईटै रूपावली छ। यहाँ हेरेर रूपहरू सम्झी वाक्यानि चिन्तयित्वा वदन्ति वा? इदानीं पूर्वं किं भवान् आसीत्, भवन्तः आसन्, इदानीं किम् अस्ति, सन्ति वदन्ति वा? रूपाणि दृष्ट्वा वाक्यानि वदन्तु। नरेशः पूर्वं सैनिक आसीत्। इदानीं वणिकम् अस्ति। उत्तमम्। अन्ये वदन्तु। बालकः पूर्व नदी किनारे आसीत्। इदानीं सः चिकित्सालय आसन्। शोभनम्। अस्ति। शोभनम्। अन्ये वदन्तु। अहं पूर्वे श्यामवर्ण आसम्, इदं श्वेतवर्ण अस्मि। पूर्वं बालक बालकः आसम्। अहं पूर्वं बालकः आसम्। इदानीं अहं युवक
अस्मि इदानीम् अहं युवकः युवकः अस्मि समीचीनं पूर्वम् एतत् स्थाने नदी आसीत् इदानीं मार्गः अस्ति इदानीं मार्गः अस्ति समीचीनं गोविन्द पूर्वं कार्यालय आसीत् इदानीं विविध इदानीं गृह घरं अस्ति विविध गृहे आसीत् उत्तमं रूपाणि स्मर्तव्यानि समीचीनं किम् आसीत् किम् अस्ति किम् आसीत् किम् अस्ति किम् आसन् किं सन्ति अस्तु युष्मत् शब्दस्य प्रयोगं कुर्वन्ति वा मध्यमपुरुषस्य प्रयोगं कर्तुं शक्नुवन्ति आं गुरु त्वं ह्य मन्दिरे आसीः इदानीं त्वं विद्यालये असि उत्तमम् आयुषः वदतु एकदा यहाँ वने आसीत् इदानीं मार्गम् अस्ति हुन्छ गुरु भवति एकदा यः वने आसीत् इदानीं मार्ग अस्ति उत्तमम् भवति अन्ये वदन्तु वदन्तु न श्रूयते वा पूर्वं त्वं बालकः आसीत् इदानीं युवकः असि इदानीं युवकः अस्ति पूर्वं बालकः आसीत् इदानीं युवकः अस्ति समीचीनं शोभनम् अन्ये वदन्तु अस्तु अग्रे अभ्यासं कुर्मः किञ्चित् अग्रे गच्छामः उदाहरणानुसारं रिक्तस्थानानि पूरयन्ति वा सः बालकः आसीत् तौ बालकौ अस्ति तौ बालकौ आस्ताम् अत्र रूपाणि पश्यामः आसीत् आस्ताम् आसन् आसीः आस्तम् आस्त आसीः आस्तम् आस्त आसम् आस्व आस्म इति रूपाणि अत्र सन्ति न वा अत्र पुनः कुर्मः वदन्तु ते बालकाः आसन् त्वं बालकः आसीत् युवां बालकौ आस्तम् यूयं बालकाः आस्त यूयं बालका आस्त अहं बालकः आसम् अहं बालकः आसम् आवां बालकौ आसम् आश्व वयं बालकौ वयं बालकाः आस्म अस्तु तर्हि अद्य एतावत् अभ्यासं कुर्मः श्वः पुनः तव तु प्रत्ययस्य वयं विशिष्टरूपेण अभ्यासं कुर्मः समीचीनम् अस्तु कः अस्ति कः आसीत् के आसन् इति भवन्तः सम्यक् रूपेण अभ्यासं कुर्वन्तु भवतु कण्टकमयमयनन्न चादायतनं सुदुष्करम्
सुभाषितं वयं पठामः। वैरं सापि पूर्वं पठितं तु नास्ति? नास्ति। गुरु यसको पीडीएफ राखिदिनु न अनलाइन। गुरु दुर्जनेन समं सत्यं वैरं चापि न कारये उष्णो दहति चाङ्गारः शीतकृष्णायते करम् दुर्जनेन समं सख्यं वैरं चापि न कारये उष्णो दहति चाङ्गारः शीतकृष्णायते करम् दुर्जनेन समं सख्यं वैरं चापि न कारये उष्णो दहति चाङ्गारः शीतकृष्णायते करम् नेन समं सख्यं वैरं चापि न कारये उष्णो दहति चाङ्गारः शीतकृष्णायते करम् दुर्जनेन समं सख्यं दुर्जनेन समं सख्यं दुर्जनेन चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम् दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम् दुर्जनेन सख्यं वैरं चापि न कारयेत् वैरेण समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतः कृष्णायते नमकरम् समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः कृष्णायते करम् मित्रता वैरं चापि न कारयेत् वैरभाव पनि नगरौँ किन उष्णो अंगारः कोयला कोयला यदि उष्णः तातो छ भने दहति करोति दहति जलाउँदछ त्यसै गरी शीतः
शीतः चिसो छ भने करम हातलाई कृष्णायते कालो बनाउँदछ। एतावत् कुर्मः। दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम्। दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम्। दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम्। अस्तु वदन्ति वा? चापी नेपालीमा यसको बनाएको छ एउटा यही शैलीमा छ। वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम्। जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम्। नराख वैरया मैत्री मूर्खको संग समान छ। चिसो कल्मस छोड्दछ। दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम्। शोभनं शोभनं। दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम्। नराख वैरया मैत्री मूर्खको संग समान छ। तातो गोलपोल छ हत्केलो चिसो कल्मस छोड्दछ। मैले अलि पहिले बनाएको थिएँ। ए उत्तमम, ठिक छ, समीचीन। गुरु चापी भनेको र अपी भनेको एउटै हो? ए हो, चापी भनेको च अपी, त्यो पनि भनेको ल चापी। वैरम च अपी वैर तापनि भनेको च भनेको पनि है। च भनेको र पनि पनि हुन्छ, अपी भनेको पनि वैरभाव पनि भन्ने अर्थमा। अस्तु अग्रे अन्ये वदन्तु। दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम्। दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम्। उत्तमं, समीचीनं।
अस्तु अद्यतनकक्षायां तावत् भवतु। सख्यं वैरं चापि न कारयेत् उष्णोदहति चाङ्गारं दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णोदहति चाङ्गारः शीतः गृह्णायते करम्। शुभरात्रि। दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णोदहति चाङ्गारः शीतः गृह्णायते करम्।